नमस्ते समृद्धि वार्ताः श्रूयन्तां प्रवाचकः डॉक्टर मारार्जी। वित्तलाभाय अश्लीलरङ्गेषु अभिनीतवती इति आरोपणम् उन्नय्य श्वेतामेनोन् महोदयां विरुद्ध्य एर्णाकुलं सेण्ट्रल् रक्षिपुरुषेण संघेन व्यवहारं कृतः अस्ति। एर्णाकुलं जिल्ला तोपुम्पडी स्वदेशी मार्टिन मेनाचेरी इति सर्वजनीनप्रवर्तकस्य निर्णये एर्णाकुलं CJM व्यवहारशाला एव व्यवहाराय निर्दिष्टः अस्ति। रतिनिर्वेदं पालेरी माणिक्यं कलिमण् प्रभृतीनां चलचित्राणाम् इतरपरस्यचित्राणाम् अश्लीलरङ्गानि सूचयित्वा श्री मार्टिन मेनाचेरी वादमुखम् आरोपयति स्म। डिमेन्शिया इति विस्मृतिरोगस्य प्रतिरोधे नूतन औषधपरीक्षणं विजयपथम् आयाति। रोष् इति अन्ताराष्ट्र औषधसङ्घः एव अस्य औषधनिर्माणस्य पश्चात्तले वर्तते। एतत् सम्बन्धप्रबन्धः कानडा राष्ट्रे टोरण्टो राजधान्यां सम्मिलित अन्ताराष्ट्रसम्मेलने रोषा इति औषधसङ्घः अवतारयति स्म। मस्तिष्कस्य नाडीकोशेषु सञ्चितानि एमिलोइड् आवरणानि एव विस्मृतिरोगस्य हेतुः। येषां विस्मृतिघटकान् नियन्त्रितुं नूतन औषधेन शक्यते। लक्षशः विस्मृतिरोगात् संरक्षितुम् अनेन औषधेन शक्यं भविष्यतीति विस्मृतिरोगविषये प्रत्याशां जनयति। धन्यवादः।